सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। किञ्चन गुरुकुलं तत्र बहवः विद्यार्थिनः विद्याभ्यासं कुर्वन्ति स्म। तेषु सुबोधः अपि अन्यतमः। सुबोधः बुद्धिमान् एव विद्यार्थी, किन्तु पठनसमये एकान्तताम् इच्छति सः। गुरुकुले तादृशं वातावरणं न भवति। सर्वे उच्चैः एव पठन्ति, अतः पठनावसरे एकाग्रचित्ततां प्राप्तुं न शक्नोति सुबोधः। तस्मात् तस्य व्यवहारे कोपतापादयः दृश्यन्ते। अन्यान् सहाध्यायिनः तर्जयते सः। उच्चस्वरेण ये पठेयुः तेषां विषये महान् अनादरः तस्य। विद्याभ्यासे तस्य प्रगतिः अपि विशेषतृप्तिकारी न आसीत्। गुरुः सूक्ष्मेक्षिकया पश्यन् एतत् सर्वम् अवगच्छति स्म। अथ कदाचित् सः शिष्यम् आहूय तस्य प्रगतेः अपर्याप्ततां ज्ञापयित्वा अपृच्छत्, वत्स, का समस्या भवतः इति। सुबोधः स्वसमस्यां विस्तरेण श्रावितवान्। एकान्ततायाः अभावस्य कारणतः अहं पठने मनः निवेशयितुं न प्रभवामि इति अवदत् सः। सम्भाषमाणौ तौ नदीतीरं गतवन्तौ। तत्र शिलानां मध्ये नदी प्रवहति स्म। तद् दर्शयन् आचार्यः अवदत्, एतां नदीं पश्य, प्रवहणं तस्याः स्वभावः। अग्रे गमनसमये सा अनेकाः शिलाः विघ्नरूपेण प्राप्नोति। तथापि सा स्वप्रयत्नं तु न त्यजति, असन्तोषं तु न अनुभवति। शिलानां मध्ये एव अवसरं परिकल्प्य अग्रे गच्छति सा। शिलाः अपि तस्याः स्पर्शतः प्रमुदिताः भवन्ति। अस्माकम् अध्ययनमपि एवमेव भवेत्। विघ्नानां मध्ये एव अवसरः अन्वेष्टव्यः। येषाम् उच्चपठनं भवतः क्लेशाय भवेत् ते अपि भवती प्रीतिमन्तः यथा भवेयुः तथा स्यात् भवतः व्यवहारः इति। शिष्यः स्वस्य दोषम् अवगतवान्। सः गुरुं प्रणम्य क्षमां याचितवान्। तदा आचार्यः पुनः अवदत्, अध्ययनं, जीवनम् इत्यादयः एवमेव। तानि विघ्नरहितानि न भवन्ति कदाचिदपि। विघ्नानां मध्ये एव जीवनम् अनुवर्तनीयम्। जीवने विघ्नाः एव मा भवन्तु इति न अपेक्षणीयं केनचिदपि। विघ्नानां मध्ये एव चिन्तारहितं जीवनं यापयितुं कौशलं सम्पादनीयं। तदा एव जीवनं सुखकरं स्यात्। एषा दृष्टिः यस्य न स्यात् सः निरन्तरं कष्टम् अनुभवति। विघ्नं दत्तवन्तं भगवन्तं निन्दति सः। भगवतः निन्दनेन किम्? विघ्नेषु सत्सु अपि कथं जीवनीयम् इत्येतत् अवगतं चेत् जीवनं कदापि कष्टाय न भवेत् इति।